पुरुपरमेशने यादिजिनेशनि पुरुपरमेशने यादिजिनेशनि इन्द्रादिवन्द्यने परज्योतिरूपाणि पुरुपरमेशने परमपवित्रने शुद्धस्वरूपने, कनकवर्णाङ्गने चन्द्रर्गतेजने परमोधारिका दिव्यशरीरने सारदिण्डु लक्षणसहितने पुरुपरमेशनेयादिजि दिपुरुषनि वृषभलाञ्चितने अयोध्याधीशने षड्वृत्तिबोधने साविरदिण्डो नामदवोडयने प्रथमजिनेशनि कैवल्यनाथने आदिजिनेशने आदिमुनीषने दिगम्बररूपने करुणसमुद्रने सुगुणसमूहने भवभीतिनाशने शरदिगम्भीरने सम्यग् दर्शन ज्ञानचरित्रे पुरु परमेशने पुरुपरमेशने रहितने ज्ञान ज्ञानप्रदीपने अमन सुचरितने संयमशीलने ज्ञान ज्ञानसुखवीर्यने समवसर परमेशने आदिजिनेशने देवने श्रीवितरागने पुरणपुरुषने संकष्टहरणनि महामङ्गलात्मने सत्यस्वरूपने क्षमादिदश गुण सहितशुद्धात्मने कुरु परमेशने आदिजिनीशने सद्गतिदातने सद्गुणभरितने कन्दर्पनाशने दिव्यध्वनिशने भावविशुद्धने जगदादिदेवने नायकजिनने कुरुपरमेशने आदिजिनेशने परमयोगीन्द्रने मुनिगणवन्द्यने योगिगणरसने सहद्गुरुजिननि वैराग्यदानन्द दातने दीपने पञ्चकल्याणद स्वामीजिनने पुरुपरमेशने आदिजिनेशने स्यान्द्वदबोधने श्रीतीर्थनाथने देवादिवने मङ्गलमहिमने कर्माष्टगळनि गीदु वीरने कैलासनाथने मुक्तिरमेशने पुरुपरमेशने, आदिजिनेशने पुरुपरमेशने आदिजिनेशने इन्द्रादिवन्द्यने परज्योतिरोपने पुरुपरमेशने आदिजिनेशने